ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। गतपाठे वयं बहुव्रीहि प्रकरणे स्मः। तत्रापि बहुव्रीहावपि पुंवद्भावः अस्माभिः आदौ पठितः, तस्य निषेधविषयः इदानीं प्रवर्तते। तत्र अस्माभिः नकोपधायाः इत्यनन्तरं ह्यः गतपाठे संज्ञापूरण्योश्च इति सूत्रं पठितम्। ततश्च अन्यः निषेधः आरब्धः वृद्धिनिमित्तस्य च तद्धितस्यारक्तविकारे इति। तस्य वृद्धिशब्देन विहिता या वृद्धिः तद्धेतुः यः तद्धितः अरक्तविकारार्थः तदन्ता स्त्री न पुंवत् इति सूत्रार्थः ज्ञातः। ततः परं स्रौघ्नीभार्यः माधुरीयते माधुरीमानिनी इत्यादीनि उदाहरणानि दृष्टानि। ततः प्रत्युदाहरणे एकैकस्य पदस्य तत्र पदचारितार्थ्यम् अस्माभिः अवगतम्। सूत्रे वृद्धिनिमित्तस्य किम् कुतः पठ्यते इति चेत् मध्यमभार्यः इत्यत्रापि पुंवद्भावनिषेधः यथा न स्यात् तदर्थं पठ्यते। यतो हि तत्र वृद्धेः निमित्तं न भवति तद्धितप्रत्ययः म इति मध्यान्मः इत्यनेन विहितः। ततः तद्धितस्य इति कुतः उच्यते इति चेत् काण्डलावभार्यः इत्यादिषु कृत प्रत्यये अणि परतः पुंवद्भावनिषेधः यथा न स्यात् तद्धिते परतः एव भवेत्, कृति परतः न भवेत् इति तदर्थं तद्धितस्य इत्युच्यते। अतः काण्डलावभार्यः इत्यत्र पुंवद्भावस्य निषेधो न भवति, अपि तु पुंवद्भावः भवत्येव इति। ततः वृद्धिशब्देन किम् नाम व्याख्यानात् वृद्धिशब्देन विहिता या वृद्धिः इति यदुच्यते तत् कुतः उच्यते इति तत्र अग्रे उदाह्रियमाणं वर्तते, प्रत्युदाह्रियमाणं वर्तते। तत्र तावद्भार्यः इति उदाहरणस्य आरम्भः, प्रत्युदाहरणस्य आरम्भः कृतः वर्तते। तस्य व्युत्पादनप्रकारः आदौ चिन्तनीयः। व्युत्पत्तिम् आदौ वयं पश्येम, ततः परं प्रकृतसूत्रेण तत्र वृद्धिनिमित्तस्य वृद्धिशब्देन इति किम् इति कुतः उक्तम् इति विषयोऽपि स्फुटतां यास्यति। भवतु। प्रत्युदाहरणमस्ति तावद्भार्यः इति। तर्हि आदौ तत्र तावती इति शब्दस्य कथं निर्माणं भवति नाम तत्र तावती इत्यत्र विद्यमानः यः वृद्धिवर्णः तकारोत्तरवर्ती आ इति, सः किं वृद्धिशब्दमादाय नागतः वर्तते वा? नागतः वर्तते चेत् कुतः नागतः वर्तते इति वयं तदा एव ज्ञातुं शक्नुमः यदा तावती इत्यस्य प्रयोगस्य पृष्ठभूमिम् एकवारं सूक्ष्मतया पश्यामः। किं कथयति व्याख्याता? तावत् परिमाणम् अस्याः, तावती, तावती इत्यस्य कः अर्थः? तावत् परिमाणम् अस्याः इति, अथवा यस्याः। तत्र उच्यते यत् तदेतेभ्यः परिमाणे वतुः इति। नाम यत् यद् तद् एतद् इति एतेभ्यः शब्देभ्यः परिमाणार्थे वतुः प्रत्ययः भवति इति कथयति। तच्छब्दात् वतुः तद्धितः, तद् इति दकारान्तात् शब्दात् तद्धितः वतुः इति प्रत्ययः विधीयते। तस्य च तत्र वत् इति अवशिष्यते।
पकारस्य इति संज्ञा उकारः उच्चारणार्थः वत् इति अवशिष्यते। तर्हि तद् वत् इति स्थितिः आयाति। तद् वत् इत्यवस्थायाम् अग्रे कथयति आसर्वनाम्नः इत्याकारः। आसर्वनाम्नः इत्यनेन तद् इत्यस्य स्थाने आत्वं नाम तद् इत्यस्य दकारः यः वर्तते तस्य स्थाने आ इति विधीयते। अतः का स्थितिः जायते त आ तच्च सर्वनाम्नः अन्त्यस्य एव भवति अलोन्त्यपरिभाषया। तद् ता आ वत् सवर्णदीर्घः भवति। तावत् इति प्रातिपदिकं निर्मितं भवति। अत्रैव अवधानं कर्तव्यं क्व आसर्वनाम्नः इत्यत्र। अत्र तद् इत्यत्र इत्यस्य दकारस्य स्थाने आ इति विहितः एवं खलु। सः यद्यपि वृद्धिवर्णः एव, वृद्धिवर्णः नास्ति इति न वदामः, नाम वृद्धिरादैच् इत्यनेन वृद्धिसंज्ञा या विहिता तत्र आ इत्यपि परिगणितः, सः वृद्धिवर्णः एव, परन्तु प्रकृते तत्र वृद्धिशब्देन विधानं नास्ति तस्य। यथा तद्धितेषु चामादेः किति च इत्यादिभिः तत्र वृद्धिशब्दमुच्चार्य वृद्धिः विधीयते, वृद्धिशब्देन तत्र वृद्धिः विधीयते। तद्वत् प्रकृते आसर्वनाम्नः इत्यनेन सूत्रेण आ इति वृद्धिवर्णः भवतु तद् इति शब्दस्य दकारस्य स्थाने इति नोच्यते, परन्तु केवलः तद् इत्यस्य दकारस्य अथवा कस्यचित् सर्वनाम्नः अन्त्यस्य वर्णस्य आ इति आदेशः भवतु इत्येव उच्यते, वृद्धिः भवतु इति न उच्यते इति अत्र अवधानं कर्तव्यम्। अस्तु, तावत् इति सिद्धं। ततः अग्रे कथयति उगितत्वात् ङीप्। तर्हि वतुप् इत्यत्र तकारोत्तरवर्ती उकारः यः अस्ति सः इतसंज्ञत्वात् गच्छति। मया पूर्वम् उच्चारणार्थः उक्तः प्रक्रियाक्रमे, तथा न इतसंज्ञत्वात् तस्य लोपः भवति। यथा उकारस्य यदा इतसंज्ञा भविष्यति तदैव अस्य उगितत्वं खलु लप्स्यते। उगितत्वे सत्येव तत्र उगितश्च इत्यनेन ङीप् इति प्रत्ययः भवति। अतः ङीपि तत्र प्रयोगः सिद्ध्यति। तावत् ई तावती सु हल्ङ्यादिना लोपः तावती इति प्रयोगः सिद्धः भवति इत्यर्थः। तत्र उच्यते तावती भार्या यस्य इति विग्रहः। अग्रे विग्रहः क्रियते तावती भार्या यस्य। तत्र पुंवत्वात् ङीपो निषेधः। केन स्त्रियाः पुंवदभार्तपुंसकादनु समानाधिकरणे स्त्रियाम् अपूर्णी प्रियादिषु इत्यनेन तत्र ङीपः निवृत्तिः भवति। ङीपः निवृत्तौ सति तावत् इत्येव अवशिष्यते। अतः तत्र तावद् भार्यः, भार्या इत्यस्य गोस्त्रीयोरुपसर्जनस्य इत्यनेन ह्रस्वे सति तावद् भार्यः सन्धिवशात् तावत् इत्यस्य तकारस्य दकारः भवति जष्ट्वेन। तावद् भार्यः इति प्रयोगः तत्र सिद्धः भवति खलु। अत्र कथयति आसर्वनाम्नः इत्याकारात्मिकां वृद्धिं प्रति वतुपः निमित्तत्वेपि खलु। आकारस्य वृद्धिशब्देन विधानाभावात् तन्निमित्त वतुबन्तस्य न पुंवत्वनिषेधः इति किल। आसर्वनाम्नः इत्याकारात्मिकां वृद्धिं प्रति, नाम आ सर्वनाम्नः इत्यनेन आ इति आदेशः विहितः, सः वृद्धिशब्दः एव सत्यम्, परन्तु तां वृद्धिं प्रति वतुप अपि च वतुपः निमित्तत्वम् अपि वर्तते। नाम तत्र आसर्वनाम्नः इति सूत्रं किं वदति, एकक्षणं, नाम वतुपः निमित्तत्वं तत्र कथं भवति। सर्वनाम्नः सर्वनाम्नः आकारादेशः भवति
दृशु वतुषु सत्यं वतुप् प्रत्ययः यदा परे दृक् इति शब्दः परे भवति यदा दृक् दृश् इति शब्दः यदा परतः भवति अपि च वतुप् इति प्रत्ययः यदा परतः भवति तदा तत्र सर्वनाम्नः आ इति आदेशः भवति सत्यम् अत्र वतुप् इति आकाराय नाम आत्वविधानाय निमित्तरूपः वर्तते निमित्तत्वेपि आकारस्य वृद्धिशब्देन विधानाभावात् परन्तु अयम् आ वृद्धिशब्देन न विहितः यथा तद्धितेषु चामादेः अथवा किति च इत्यादिभिः विधीयते वृद्धिशब्दमुच्चार्य अयम् आ न विहितः विधानाभावात् तन्निमित्तवतुबन्तस्य न पुंवत्वनिषेधः अतः तत्र नाम तस्य आकारस्य विधानाय वतुप्रत्ययः भवति तादृश वतुबन्तस्य शब्दस्य पुंवत्वनिषेधः न भवति यदि तु एतादृशः अर्थः व्याख्यानबलात् न स्वीक्रियते कीदृशः नाम वृद्धिशब्देन विहिता या वृद्धिः इति तर्हि तु प्रकृते वृद्धिशब्देन आ इति नागतः वर्तते अतः तस्मिन् आविधाने सत्यपि पुंवद्भावनिषेधः स्यात् तावती भार्यः इति अनिष्टप्रयोगः स्यात् प्रयोगस्तु अपेक्षितः तावद्भार्यः इत्येव अतः प्रकृते पुंवद्भावनिषेधः एतादृक्प्रयोगेषु पुंवद्भावनिषेधः यथा न स्यात् तदर्थं तत्र वृद्धिशब्देन विहिता या वृद्धिः इत्युच्यते एवं खलु तर्हि इदम् अग्रिमं प्रत्युदाहरणम् अस्माभिः दृष्टम् अग्रे कथयति रक्ते त्विति मूले उक्तम् रक्ते तु काषायी कन्था यस्य सः काषायकन्थः इति तत्र प्रतिषेधः कृतः खलु सूत्रे एव किमुक्तम् अरक्तविकारे नाम सः तद्धितप्रत्ययः यः भवति वृद्ध्यर्थं निमित्तीभूतः सः रक्तार्थः न स्यात् विकारार्थोऽपि न स्यात् अतः यत्र तु रक्तार्थः सः तद्धितप्रत्ययः विहितः वर्तते तत्र तु पुंवद्भावनिषेधो न भवति तस्य उदाहरणं किम् इदमेव किम् काषायकन्थः काषायी कन्था यस्य सः काषायकन्थः अस्तु तत्र कथम् अत्र नाम रक्तार्थत्वं भवति तत् इदानीम् अग्रे दृश्यते अस्माभिः किमुच्यते व्याख्यात्र रक्ते अर्थे विद्यमानस्य तद्धितस्य न पुंवत्वनिषेधः इत्यर्थः समीचीनम् तर्हि तत्र कथयति काषायी इति साधनीयं खलु आदौ तर्हि कथं तस्य विग्रहः काषायः अर्थात् गैरिकः नाम कषायवर्णयुक्तः इति कः धातुविशेषः तेन रक्ता काषायी इति कथं तत्र कषाय इति मूलशब्दः भवति कषाय इति शब्दात् कथयति अग्रे तेन रक्तं रागात् इति तद्धितेषु पठिष्यते सूत्रम् इत्यनेन सूत्रेण अणि नाम अणि परतः नाम अण् प्रत्ययः भवति अतः का स्थितिः आयाति कषाय अण् इत्यवस्थायां तत्र णित्वे परतः आदिवृद्धिः भवति केन तद्धितेषु चामादेः काषाय यस्य इत्यनेन यकारोत्तरवर्ति यः अकारः अस्ति तस्य लोपः भवति काषाय काषाय इति लोपः इत्यस्य लोपः भवति आदिवृद्धि एवं सत्यम् आदिवृद्धि अस्माभिः पूर्वमुक्त प्रक्रियानुसारम् अधुना कर्तव्या आदिवृद्धिः काषाय काषाय इति सिद्ध्यति काषाय इत्यवस्थायां टिड्ढाणयद्वयसजदग्नञ् इत्यादिना सूत्रेण ङीप् इति प्रत्ययः भवति काषाय इ पुनः भत्वात् अकारलोपः काषायी सु हल्ङ्ग्यादिना लोपः काषायी इति सिद्ध्यति खलु कन्था शब्दस्य अर्थविषये तत्र
संज्ञायाम् तत्र अस्माभिः तत्पुरुषप्रकरणस्य अन्ते सूत्रं पठितमासीत् खलु। उपज्ञोपक्रमं तदाद्याचिख्यासायां नैव ततः प्राक्तनमेकं सूत्रं संज्ञायां कन्थोषीनरेषु, तत्रापि कन्थाशब्दस्य विषये चर्चा कृता आसीत्। विस्तरेण अन्यान् अर्थान् ज्ञातुं कोशोऽपि द्रष्टव्यः। अतः तत्र काषायकन्थः इति प्रयोगः सिद्धः भवति। तर्हि विषयः कः? विषयः अस्ति तत्र कथयति पुंवत्वे ङीपो निवृत्तिः, काषायी कन्था यस्य इति विग्रहे स्त्रियाः पुंवतभाषपुंसकादम् इत्यनेन ङीपः निवृत्तिः भवति। काषाय कन्थः, कन्था इत्यस्य तु ह्रस्वः गोस्त्रियोरुपसर्जनस्य इत्यनेन भवति। काषाय कन्थः इति सिद्ध्यति। कथयति अत्राणः तद्धितस्य रक्तार्थकत्वात् न पुंवतनिषेधः, न पुंवत्वनिषेधः। एवं खलु। रक्तार्थकत्वम् अस्ति कस्य? अणः, तद्धितरूपस्य अणः। कुतः? यथा तेन रक्तं रागात्, तेन रक्तम् इत्यस्मिन् अर्थे सः अणविहितः। अतः सूत्रे एव अतद्धित अरक्तविकारे इति निषेधबलादेव प्रकृतिपुंवतनिषेधः पुंवत्वनिषेधो न भवति, अपितु पुंवत्वं भवत्येव इत्यर्थः। एवं खलु। तर्हि तत्र उच्यते तर्हि काषायकन्थः इति रूपं सिद्धम्। अग्रे उच्यते किमुच्यते? अपरः अपि निषेधः उक्तः खलु, नाम विकारार्थे अपि प्रत्ययः न स्यात् सः तद्धितप्रत्ययः, यः वृद्ध्यै निमित्तरूपः वर्तते। तर्हि कथयति विकारेत्विति मूले किं कथयति? विकारे तु हैमीमुद्रा यस्य इति हैममुद्रिकः। तर्हि प्रकृते हैमी इत्यत्र यः तद्धितप्रत्ययः वर्तते सः विकारार्थे विहितः वर्तते। कथं विहितः वर्तते तदेकवारं पश्यामः। विस्तरस्तु तद्धितप्रकरणे अवलोकयिष्यते। किं कथयति? विकारार्थे विद्यमानस्य तद्धितस्य न पुंवत्वनिषेधः इत्यर्थः। तर्हि तत्र हैमीति कथं तत्र सिद्धिः इति चेत् हेम्नः विकारभूता इत्यर्थः। कस्य? हैमी इत्यस्य। हेम नाम सुवर्णम्। तर्हि कथयति अग्रे अनुदात्तादेश्च इत्यं इति ऐं कस्मिन् अर्थे? हेम्नः विकारः, तस्य विकारः इत्यस्मिन् अर्थे। तस्य विकारः इति तद्धितेषु पठिष्यते। अतः तत्र हेम्नः विकारः इत्यस्मिन् अर्थे ऐं इति प्रत्ययः भवति। का स्थितिः जाता? हेम इत्यत्र मूलशब्दः भवति हेमन् इति। हेमन् ऐं इत्यवस्थायां नस्तद्धिते इत्यनेन टिलोपः प्रायः तेन एव, यथा नान्तत्वम् अस्ति परतः तद्धितप्रत्ययोऽपि वर्तते। अतः हेमन् इत्यत्र अन् इति यः भागः अस्ति तस्य लोपः भवति। हेम अ हेम इति आयाति। एवं खलु। आदिवृद्धिः केन? तद्धितेषु जामादेः। कुतः? यतः ऐ इति ङित् अस्ति, ङिति परतः अपि तेन वृद्धिः क्रियते। हैम इति आयाति। हैम इत्यस्मात् स्त्रीत्वविवक्षायां ङीप्। हैम केन? टिड्ढाणै इत्यनेन। कुतः? तत्र अयः अपि परिगणनं कृतं। कुत्र? टिड्ढाणै द्वैसज टिड्ढाणै अण ऐं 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 इत्यत्रैव तत्र परिगणितः वर्तते ऐं इति शब्दः, ऐं इति प्रत्ययः। अतः अञ्यन्तत्वात् टिड्ढाणै इत्यनेन ङीपि हैम इ मकारोत्तरवर्ति अकारस्य लोपः। हैम इ हैमीति रूपं सु हल्ङ्यादिना सोर्लोपः। तत्र कथयति हैमी मुद्रिका यस्य, मुद्रिका नाम आभूषणविशेषः,
यस्य नाम अस्य मुद्रिका हैमी वर्तते इति। अतः हैममुद्रिकः इति तत्र प्रयोगः भवति। तत्र किम् उच्यते, हैमी मुद्रिका इत्यवस्थायां पुंवत्वे ङीपो निवृत्तिः, नाम स्त्रियाः पुंवद्भाषितपुंसकादनम् इत्यनेन तत्र पुंवद्भावः भवति, ङीपः च निवृत्तिः भवति। हैम इत्येवं रूपेण एव तत्र शब्दः श्रूयते। मुद्रिका इत्यस्य तु गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवति। हैममुद्रिकः, हैममुद्रिका, ततः सु इत्यस्य ऋत्वादिकं विधाय हैममुद्रिकः इति प्रयोगः लभ्यते। तत्र कथयति, अत्र अयः तद्धितस्य विकारार्थकत्वात् न पुंवत्वनिषेधः। प्रकृते अञ्यः विहितः वर्तते, यः वृद्ध्यर्थं यः कारणीभूतः वर्तते सः विकारार्थः वर्तते। अतः विकारार्थे तद्धिते परतः तु क्षन्तव्यः, विकारार्थे तद्धित प्रत्यये परतस्तु तत्र पुंवत्व निषेधो न भवति, अर्थात पुंवद्भावः भवत्येव सूत्रे एव अरक्तविकारे इति निषेध सामर्थ्यात्। अतः हैममुद्रिकः इत्येव प्रयोगः भवति, हैममुद्रिका हैमीमुद्रिकः इति प्रयोगो न भवति इति। तत्र एतावत्पर्यन्तं सूत्रे विद्यमानस्य सर्वस्यापि पदस्य चारितार्थ्यं प्रयोजनम् उक्तवान्, प्रत्युदाहरणानि अपि प्रस्तूय सम्यक् तत्र सूत्रस्य अर्थम् अस्माकं बुद्धौ, सूत्रस्य कार्यं, सूत्रस्य प्रयोजनम् अस्माकं बुद्धौ उपवेशितवान् ग्रन्थकारः। अधुना अत्र अग्रे अस्ति कश्चन अतीव विशिष्टः विचारः। सः विचारः अस्माभिः विचारणीयः अस्ति। अतः तस्य विचारस्य, अग्रे या पङ्क्तिः अस्ति तस्याः पङ्क्तेः तत्र अवतरणिका अतीव युक्त्या ग्रन्थकारेण, नाम व्याख्याग्रन्थकारेण उपस्थाप्यमाना वर्तते। अतः तस्याम् अवतरणिकायाम् एकैकोऽपि अंशः, नाम एषा अवतरणिका पूर्वपक्षत्वेन अस्ति इति वक्तुं शक्यते। अतः तत्र एकैकोऽपि अंशः अवधानेन श्रोतव्यः। ततः परमेव अग्रे या पङ्क्तिः उक्ता वर्तते मूले, वृद्धिशब्देन वृद्धिं प्रति फलोपधानाभावादिह पुंवत् वैयाकरणभार्यः सौवश्वभार्यः इत्यादिषु प्रयोगेषु तत्र अस्माकम् अवगमनं भविष्यति। अतः अवतरणिकागतः विषयः तत्र अवधानेन श्रोतव्यः। समीचीनम्। तर्हि तत्र कथयति स्यादेतत् इति। इतः पूर्वमपि भवद्भिः बहुत्र तत्र स्यादेतत् इति शब्देन कस्यचित् महतः पूर्वपक्षस्य उपस्थापनं कुर्वन् एषः ग्रन्थकारः लक्षितः स्यात्। अतः तत्र इदानीम् उच्यते, श्रूयताम्, एकाग्रतया श्रूयताम्। सरलः विचारः, परन्तु तदेव अवधानेन श्रोतव्यः। किं कथयति? व्याकरणं स्यादेतत्, नाम इदं स्यात्। किं स्यात् कथयति? व्याकरणम् अधीते वेत्ति वा? या स्त्री व्याकरणम् अधीते वेत्ति वा स्त्री वैयाकरणी। कथं सिद्ध्यति? तदधीते तद्वेद इति अण। तदधीते तद्वेद नाम तत् अधीते अथवा तद्वेद, वेद नाम जानाति इति, तस्य अध्ययनं करोति
इत्यस्मिन् अर्थे अथवा तद्वेद नाम तज्जानाति इत्यस्मिन् अर्थे तत्र अण् इति प्रत्ययः विधीयते। तदधीते तद्वेद इत्यनेन एव सूत्रेण विधीयते। तच्च सूत्रम् अस्माभिः तद्धितप्रकरणेषु अग्रे पठिष्यते। वैयाकरणी इत्यस्य रूपसिद्धिम् आदौ वदन्नस्ति। तर्हि तत्र किं व्याकरण इति शब्दात् अण् प्रत्ययः व्याकरण अण् कथयति यस्येच इत्याकारलोपः यस्येच इत्यनेन णकारोत्तरवर्ती यः अकारः तस्य लोपः व्याकरण आ व्याकरण इति आयातम् तत्र अण् इति णित् अस्ति अतः कथयति अग्रे अणहणित्वात् तन्निमित्तिकायाः यकारस्य तन्निमित्तिकायाः यकाराकारस्य यकाराकारः कः व्याकरणम् इत्यत्र यकारात् परः यः आकारः अथवा यकारे यकारस्य आकारः यकारोत्तरवर्ती आकारः इत्यर्थः एवं खलु। अणः णित्वात् तन्निमित्तिकायाः नाम अणन्निमित्तीकृत्य प्रवर्तते या वृद्धिः सा वृद्धिः तद्धितेषु चामादेः इत्यनेन कस्य कथयति यकाराकारस्य नाम व्याकरण इत्यत्र व्या इत्यत्र यकारात् परः यः आकारः तस्य किं कथयति अग्रे पर्जन्यवल्लक्षण प्रवृत्त्या नाम पर्जन्यवल्लक्षणस्य प्रवृत्तिः अस्ति। कुतः इदमुच्यते यद्यपि पर्जन्यवल्लक्षणप्रवृत्तिः अस्माभिः बहुधा चर्चिता अस्ति पूर्वमपि तर्हि पर्जन्यवल्लक्षणप्रवृत्तिः नाम अत्र कुतः चिन्त्यते नाम प्रकृते आ इत्यस्य वृद्धिः प्राप्ता परन्तु आ इति तु आदौ एव वृद्धिवर्णः अस्ति अतः अणन्निमित्तीकृत्य आ इत्यस्य वृद्धिविधानेन किम् इत्येतत् सत्यं पर्जन्यवल्लक्षणप्रवृत्तिः भवति शास्त्रे अपि। नाम मेघः वर्षति तटे तर्हि तटे तस्य वर्षणं यदा भवति तदा समुद्रे अपि तस्य वर्षणं भवति अथवा नद्यामपि वर्षणं भवति। तर्हि तत्र तटे मेघस्य वर्षणं तु प्रयोजनयुक्तं समुद्रे किमपि प्रयोजनं नास्ति। कुतः यतः तत्र तु आदौ एव जलं वर्तते इति चेत् तटे एव वर्षणं भवतु इति कथं भोः केवल तटप्रदेशे एव वर्षणं भवतु समुद्रे वर्षणं न भवतु जले वर्षणं न भवतु इति कथं वक्तुं शक्नुमः। तादृशी प्रकृतेः व्यवस्था नास्ति। मेघः आगच्छन् सर्वत्र वर्षति। एवमेव प्रकृते वृद्धिरूपः यः मेघः विहितः आचार्येण तद्धितेषु चामादेः सः यत्र वृद्धिवर्णः नास्ति तस्य स्थाने अपि वृद्धिं करोति। अपि च प्रकृते यः आदावेव वृद्धिवर्णः वर्तते जलरूपः आ इति समुद्रे जलरूपः तस्यापि तत्रापि तत्र वृद्धिरूपी वर्षणं भवति। कस्य वृद्धिरूपिणः मेघस्य एवं खलु। अतः तत्र तद् कथयन् सः भावः प्रकृते वर्तते इति बहुत्र अस्माभिः पूर्वमपि अयं न्यायः चर्चितः अस्ति। अतः प्रकृतेपि एतेन उक्तः इति कृत्वा अत्र अस्माभिः किञ्चित् व्याख्यातः यद्यपि अस्य मुख्यः विषयः एषः न परन्तु सम्बद्धविषयः वर्तते अतः बुद्धौ स्थापयितुं शक्यते भवतु। तर्हि यकारात् आकारस्य पर्जन्यवल्लक्षणप्रवृत्त्या प्राप्तायाः वृद्धेः नाम तस्य आकारस्य वृद्धिः प्राप्यते। केन प्राप्यते तद्धितेष्वचामादेः इत्यनेन प्राप्यते। कं प्रत्ययं निमित्तीकृत्य प्राप्यते इत्येतत् अण् इति प्रत्ययं निमित्तीकृत्य प्राप्यते। सः अण् णित् इत्यतः प्राप्यते इति प्राप्तायाः वृद्धेः अग्रे कथयति नैवाभ्याम् इति निषेधः। नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्यामैच इत्यनेन सूत्रेण निषेधः क्रियते एवं खलु। तां वृद्धिं प्रपाद्य प्रकृते तेन सूत्रेण किं क्रियते चेत् यकारात् अग्रे कथयति वृद्धेः निषेधस्तु क्रियते एव परन्तु अन्यदपि किमपि क्रियते। किम् आदौ तु उच्यते न नाम वृद्धिः न तर्हि वृद्धिः न तर्हि किं तर्हि उच्यते किम् उच्यते यवाभ्याम् इति सूत्रं नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्यामैच
प्राक्तनप्रकरणे न पठितम्, अग्रे पठिष्यते। नैवाभ्यां पदान्ताभ्यां पूर्वौ तदाभ्यामयि च सत्यं तद्धितेषु एव पठिष्यते। क्षणमेकं पूर्वमस्माभिः पठितमिति न स्मरामि अहम्। सत्यम् अग्रे अग्रे एव पठिष्यते। एतावता तत्सूत्रं नायातं वर्तते। अतः तद्धितेषु तस्य सूत्रस्य विस्तरेण पठनं करिष्यते। सद्यः तु वृद्धिं प्रबाध्य तत्सूत्रं प्रवर्तते इत्येव बुद्धौ स्थाप्यताम्। भवतु। आम्, तर्हि किं तेन क्रियते? वृद्धिविधानं न क्रियते, एकं कार्यं तु क्रियते। अपरं कार्यं किं क्रियते तदुच्यते। किम्? यकारात् प्राक् नाम व्याकरण इत्यत्र व्या इत्यत्र यः य इति श्रूयते तस्मात् प्राक् ऐकारागमः च नाम ऐकारागमः क्रियते। एवं खलु? अतः तत्र का स्थितिः जायते? व ऐ या करण। अतः वैयाकरण इति शब्दः निर्मितः भवति। तत्र स्त्रीत्वविवक्षायां टिड्ढाणयद्वयसर्जदग्न इत्यादिना सूत्रेण नीप् इति प्रत्ययः भवति। वैयाकरण ई तत्र णकारोत्तरवर्ती यः अकारः तस्य लोपः यस्य च इत्यनेन पुनः वैयाकरणी इति सु हल्ङ्यादिना लोपः वैयाकरणी इति प्रयोगः सिद्ध्यति खलु? तर्हि वैयाकरणी का एतावता आगता? या व्याकरणम् अधीते अथवा वेत्ति अथवा जानाति या सा वैयाकरणी भवति इत्यर्थः। तत्र अग्रे उच्यते किम्? वैयाकरणी भार्या यस्य इति बहुव्रीहौ पुंवत्वे खलु नीपः निवृत्तौ वैयाकरण भार्यः इति रूपम्। एवं खलु? स्त्रियाः पुंवद्भाषपुंसकादनुंस् इत्यादिना सूत्रेण पुंवद्भावः भवति। वैयाकरण भार्यः इति प्रयोगः सिद्ध्यति। एवं खलु? एतावता वैयाकरण भार्यः इत्यस्य रूपसिद्धिः बुद्धौ स्थापनीया। अग्रे नाम वैयाकरण भार्यः इति तद् व्याकरणम् अधीते इत्यतः आरभ्य वैयाकरण भार्य इत्येतावत् पर्यन्तं या प्रक्रिया अस्माभिः पठिता तत्र अवधानं कर्तव्यम्। अग्रे तत्र एतादृशः एव अन्यः कश्चन प्रयोगः। एवं खलु? तत्र उच्यते शोभनः अश्वः यस्य सः स्वश्वः खलु? शोभनः यस्य सः स्वश्वः सु इति उपसर्ग सु इति पूर्वपदं भवति, उत्तरपदम् अश्व इति भवति। बहुव्रीहि समासः तत्र क्रियते। स्वश्व इति रूपं साध्यते। एवं किल? तत्र स्वश्वस्य अपत्यं स्त्री इत्यस्मिन् अर्थे कथयति। अग्रे कथयन्नस्ति तथा स्वश्वस्य अपत्यं स्त्री इत्यत्र स्वश्व इति शब्दात् अत इति आदौ प्राप्नोति। अदन्तात् इति प्राप्नोति। कस्मिन् अर्थे? अपत्यार्थे प्राप्नोति इति इयः अपवादः शिवाद्यण् शिवादिभ्योण् इत्यनेन सूत्रेण अण् इति प्रत्ययः भवति। का स्थितिः जायते? स्वश्व अण् यस्य च इति लोपः। नाम स्वश्व इत्यत्र वकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति। स्वश्व आ इति लभ्यते। स्वश्व इति आयाति। तत्र प्रथमवकारात् परस्य स्वश्व इत्यत्र वकारद्वयं वर्तते खलु? तत्र प्रथमवकारः यः वर्तते स्व इति। यतः आदिवृद्धिः वक्तव्या चेत् तर्हि आदिः एव अच ग्राह्यः तत्र। तर्हि स्वश्व इत्यत्र आदिः अच अस्ति, वकारोत्तरवर्ती अकारः। उच्यते किं कथ्यते? प्रथमवकारात् परस्य अकारस्य आदिवृद्धेः नैवाभ्यां पदान्ताभ्यां पूर्वौ तदाभ्याम् ऐचित्यनेन सूत्रेण निषेधः भवति। वृद्धिः न भवति न इति।
निषेधः भवति। पर्जन्यवल्लक्षणन्यायप्रसङ्गः नास्ति। कुतः? यतः प्रकृते आ इति नास्ति, वकारात् परः आ इति नास्ति, सः तु अ इति अस्ति, तस्य तु वृद्धेः प्राप्तिः भवत्येव। अतः पर्जन्यवल्लक्षणप्रवृत्तिन्यायः प्रकृते नापेक्षितः। भवतु प्रकृतमनुसरामः। तर्हि वृद्धेः निषेधः कृतः नैवाभ्याम् इत्यत्र विद्यमानेन न इत्यनेन पदेन। ततः निषेधः कृतः, परन्तु अन्यदपि कार्यं तेन विधीयते। किं क्रियते? प्रथमवकारात् प्राक् औकारागमश्च खलु। पूर्वौ तु ताभ्याम् ऐच् ऐच् इति उच्यते। ऐचि वर्णद्वयं भवति, ऐ इति अपि च औ इति भवति। तत्र क्रमशः यकारात् पूर्वम् ऐ इत्यस्य आगमः भवति, वकारात् पूर्वम् औ इत्यस्य आगमः भवति, एवं खलु। विस्तरेण तत्सूत्रमग्रे पठिष्यति मया उक्तमेव। अतः औकारागमः भवति। का स्थितिः जायते? स् औ वश्व, एवं खलु। मेलनेन किं जायते? सौवश्व इति आयाति। सौवश्व इति सिद्धं भवति। नाम सौवश्वः कः? नाम अत्र अपत्यार्थः अण् इति प्रत्ययोऽपि वर्तते अस्मिन्। तत्र सौवश्व इति शब्दात् स्त्रीत्वविवक्षायाम् टिड्ढाणै द्वयसजदग्नै मात्र च तय ठक्ठैं कैं कुर्पः इत्यनेन सूत्रेण ङीप् इति प्रत्ययः भवति। कुतः? यतो हि प्रकृते यः वर्तते सौवश्व इति शब्दः स अण्णन्तः वर्तते, तस्य अन्ते अण् इति प्रत्ययः वर्तते। अतः सौवश्व सौवश्वी इति प्रयोगः सिद्ध्यति। सौवश्वी नाम सुवश्वस्य पुत्री, अपत्यम् इत्यर्थः। अग्रे कथयति सौवश्वी भार्या यस्य इति बहुव्रीहौ पुंवत्वे। पुंवत्वं भवति केन? स्त्रियाः पुंवदभाषितपुंसकादनुम् इत्यनेन पुंवत्वे ङीपः निवृत्तौ सौवश्वभार्यः इति प्रयोगः भवति इति रूपम् इति स्थितिः। तर्हि वैयाकरणी इत्यस्य प्रयोगस्य अपि च सौवश्वी इत्यस्य प्रयोगस्य च कथं रूपसिद्धिः जाता इति अस्माभिः दृष्टम्। तत्र अवधानं कर्तव्यम्। तत्र अग्रे कथयति अत्रोभयत्रापि आदिवृद्धेः नाम उभयत्रापि नाम क्व? नाम वैयाकरणी इत्यत्र अपि सौवश्वी इत्यत्र इति प्रयोगद्वये अपि आदिवृद्धि नाम आदिवृद्धिः या विहिता अस्माभिः। वैयाकरणी इत्यत्र अणिपरतः तद्धितेषु चामादेः इत्यनेन सौवश्वी इत्यत्रापि अणिपरतः तद्धितेषु चामादेः इत्यनेन। आदिवृद्धेः नैवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामैच् इति निषेधेऽपि अणः तद्धितस्य णित्वेन नाम यः अण् विहितः उभयत्रापि अण् विहितः अस्ति तस्य अणः तद्धितस्य नाम तद्धितप्रत्ययस्य अणः णित्वेन स्वरूपयोग्यवृद्धिनिमित्तत्व अनपायात् पुंवत्वनिषेधः दुर्वारः इति। एवं खलु। नैवाभ्याम् इत्यनेन निषेधः कृतः। कस्याः? वृद्धेः कृतः। निषेधेऽपि अणः तद्धितस्य णित्वेन तत्र प्रकृते यः अण् वर्तते सः अण् तद्धितप्रत्ययः वर्तते, अपि च णित् प्रत्ययः सः वर्तते। स्वरूपयोग्यवृद्धिनिमित्तत्व अनपायात् नाम प्रकृते तत्र या वृद्धि ऐच आगमरूपेण अपि यः वृद्धिवर्णः आगतः वर्तते ऐ इति अपि च औ इति सः वृद्धि तत्र तस्य सः वृद्धिवर्णः तत्र वृद्धिशब्दम् आश्रित्य एव प्रवृत्तः वर्तते। किं कथयति? स्वरूपयोग्यवृद्धिनिमित्तत्व अनपायात् नाम तत्र
ऐ इति वृद्धिवर्णः एव अस्ति, औ इति वृद्धिवर्णः एव अस्ति। अपि च सः तेन आदौ तत्र अण् इत्यत्र यः णित् वर्तते तन्नितं निमित्तीकृत्य या वृद्धिः प्राप्ता आद्यः अचः सा वृद्धिः निषेधिता, तस्य तां वृद्धिं निषिध्य प्रकृते आगमरूपेण ऐ इति वर्णः अपि च औ इति वर्णः आगतः वर्तते। अतः प्रकृते यद्यपि साक्षात् वृद्धिशब्दम् उच्चार्य न आगतः, परन्तु यस्य निषेधं कृत्वा एषः ऐ अथवा यस्य निषेधं कृत्वा यस्याः निषेधं कृत्वा एषः ऐ प्रकृते, अपि च यस्याः निषेधं कृत्वा प्रकृते यः औ इति आगतः वर्तते सा तु वृद्धिरेव खलु। एवं खलु। अपि च सा वृद्धिः तद्धितेषु चामादेः इत्यनेन प्राप्यमाणा आसीत्, अपि च तद्धितेषु चामादेः इत्यनेन तु वृद्धिशब्दमुच्चार्य वृद्धिः खलु विधीयते। अतः सा वृद्धेः तस्याः वृद्धेः निषेधः कृतः, परन्तु अत्र एकः एव भेदः वर्तते। नयवाभ्याम् इत्यनेन यः ऐच् इति कृतः, अपि च नाम वैयाकरणी इत्यत्र ऐ, अपि च सौवश्व इत्यत्र औ, सः स्वरूपयोग्य वृद्धिनिमित्तत्वं भजते। नाम स्वरूपेण तु सः वृद्धिवर्णः एव अस्ति खलु। अतः पुंवत्वनिषेधः प्रकृते दुर्वारः, नाम पुंवत्वनिषेधः अत्र भवेत् खलु। कथं तर्हि वैयाकरणीभार्यः, कथं तर्हि वैयाकरणभार्यः अथवा सौवश्वभार्यः इत्युच्यते। वैयाकरणीभार्यः सौवश्वीभार्यः इति खलु कथनीयम्, एवं खलु। तर्हि तत्र उच्यते, नाम एषः पूर्वपक्षः बुद्धौ स्थापनीयः। यद्यपि अत्र किञ्चित् भवन्तः यथा अस्माभिः तावती भार्यः इत्यत्र विचारः कृतः खलु, तादृशी शङ्का भवतां मनसि स्यात्। का शङ्का? नाम यथा तावती भार्या इत्यत्र तकारोत्तरवर्ती यः आकारः तत्र श्रूयते, नाम द स्थाने यद् आत्वं विहितं तद् आत्वं तत्र वृद्धिशब्दमुच्चार्य नायातं, वृद्धिशब्देन सः आकारः नागतः। अतः प्रकृते अपि तत्र ऐच् इति आगमः यः कृतः वर्तते, नाम ऐ इति आगतः या औ इति आगतः, सः केन विहितः? सः नैवाभ्यां पदान्ताभ्याम् इत्यनेन खलु विहितः। वृद्धेः निषेधं कृत्वा खलु विहितः। अतः वृद्धेः निषेधं कृत्वा तत्र निषेधस्तु वृद्धेः एव वर्तते, विधाने वृद्धिशब्दः तत्र न प्रयुक्तः वर्तते। विधाने तत्र वृद्धिशब्दः न प्रयुक्तः इति कृत्वा तत्र यः ऐ इति विहितः अपि च औ इति विहितः यवाभ्यां प्राक्, तर्हि सः तु वृद्धिशब्दम् आदाय नागतः। अतः प्रकृते पुंवद्भावस्य निषेधः न भवितुम् अर्हति। केन? वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इत्यनेन। अतः वैयाकरणभार्यः सौवश्वभार्यः इत्येव वक्तव्यम् इत्येतत् सत्यं, वस्तुतः सिद्धान्तः स एव, तथैव अग्रे वक्तव्यं। परन्तु तत्र नैवाभ्याम् इत्यनेन सह वृद्धेः कश्चन अन्तःसम्बन्धः वर्तते। कुतः? यदा वृद्धिं निषिध्य सः प्रकृते सः ऐकारः स च औकारः प्रकृते प्रवृत्तः वर्तते। सः अन्तःसम्बन्धः कथं प्रतिपाद्यते? तत्र कश्चन सिद्धान्तः पश्चात् उच्यते, तदर्थम् अग्रे पङ्क्तिः उच्यमाना वर्तते। यद्यपि सिद्धान्तः भवद्भिः ज्ञातः एव अस्ति, परन्तु तत्र कथं सः ग्रन्थकारः प्रतिपादयन् अस्ति इति इदानीम् अग्रे द्रष्टव्यं वर्तते। किं कथयति? इत्यत आह, किम् आह नाम किं? पुंवत्वनिषेधः दुर्वारः, नाम पुंवत्वनिषेधः प्रकृते प्रवर्तेत एव। कुतः? तदेव गतपङ्क्तौ किमुक्तम्? अत्रोभयत्रापि आदिवृद्धेः नैवाभ्यामिति निषेधेऽपि अणः तद्धितस्य णित्वेन स्वरूपयोग्यवृद्धिनिमित्तकत्व अनपायात्। पुंवत्वनिषेधः दुर्वारः, पुंवत्वस्य निषेधः प्रकृते न स्यात् इति। तर्हि पुंवत्वस्य निषेधः यदि न स्यात् तर्हि वैयाकरणीभार्यः सौवश्वभार्यः इति रूपं स्यात् इति तत्र उच्यते अग्रे। किम्? इत्यत आह वृद्धिं प्रति फलोपधानाभावादिह पुंवदिति इति।
कथयति प्रति इत्यनन्तरं निमित्तस्य तद्धितस्य इति शेषः। नाम वाक्ये तत्र प्रति इति उक्तं खलु, निमित्तस्य तद्धितस्य इति योजयित्वा वाक्यम् अवगन्तव्यम् इत्यर्थः। किमुक्तं? वृद्धिशब्देन वृद्धिं प्रति निमित्तस्य तद्धितस्य फलोपधानाभावात् इह पुंवत्वमेव भवति इत्यर्थः। अस्याः पङ्क्तेः इदानीम् अग्रे समन्वयनं द्रष्टव्यम्। किं कथयति? अणः वृद्धिनिमित्तस्य यत् फलं वृद्धिः, अणः नाम अणः वृद्धिनिमित्तस्य यत् फलं, वृद्धिनिमित्तः यः अण वर्तते तस्य वृद्धिनिमित्तस्य अणः किं फलं वर्तते? वृद्धिः। तेन उपधानम्, उपधानं नाम तात्कालिक साहित्यं यद् वर्तते तद् उपधानं भवति। उपधानं नाम तात्कालिक साहित्यं। सहस्य भावः साहित्यं, सह इत्यस्य भावः साहित्यम् इत्युच्यते। नाम साहचर्यम् इत्यर्थः। किमुच्यते? पुनः पठनीयम्। अस्य नाम फलोपधानाभावात्, फलोपधानाभावात् इत्यस्य अर्थः अस्माभिः अवगम्यमानः वर्तते। अणः वृद्धिनिमित्तस्य यत् फलं वृद्धिः, तेन उपधानम्, उपधानम् अर्थात् तात्कालिक साहित्यं तदभावात् इत्यर्थः। नाम तात्कालिक साहित्यस्य अभावात् इत्यर्थः। एवं खलु? नाम अणः वृद्धिनिमित्तस्य यत् फलं वर्तते वृद्धिः, वृद्धिरूपं फलं यत् वर्तते तेन उपधानं, नाम तेन उपधानं नाम तेन किं? तेन फलेन उपधानम्, उपधानं नाम तात्कालिक साहित्यं तदभावात्, नाम तस्य अभावात्। कुत्र? मूले यदुक्तं फलोपधानाभावात् इति। अतः निमित्त वृद्धि शब्देन मूलपङ्क्तिं पश्यन्तु। वृद्धि शब्देन वृद्धिं प्रति निमित्तस्य तद्धितस्य यत् फलं तत्फलस्य साहित्याभावात्, नाम तात्कालिक साहित्याभावात् इत्यर्थः। नाम तात्कालिक साहचर्याभावात् इत्यर्थः। तदहं वदामि, इतोपि सरलीकरोमि। नाम प्रकृते ऐच विहितः खलु। वैयाकरण इत्यत्र ऐ, सौवश्व इत्यत्र औ। अतः सः तु निवृत्तः, तस्य तु निषेधः कृतः। सः तु इदानीं तत्र नास्ति एव। यद्यपि वृद्धिशब्दम् उच्चार्य एव तत्र वृद्धिः प्राप्ता आसीत् आद्यस्य अचः, केन? तद्धितेषु चामादेः। परन्तु तस्य इदानीम् ऐचा साहित्यं नास्ति, नाम ऐचा तस्य सहभावः नास्ति। सः तु गतः इदानीं, सः तत्र न तिष्ठति। अतः वृद्धिशब्दः ऐचि न सङ्क्रान्तः भवति, ऐचि न प्रविष्टः भवति। न प्रविष्टः भवति तर्हि सः ऐच् वृद्धिशब्दम् उच्चार्य तत्र न विहितः भवति, न विहितः भवति। अत एव तत्र पुंवद्भावस्य निषेधोऽपि न प्रवर्तते इति। यदि वृद्धिशब्दम् उच्चार्य एव तत्र ऐ इति विहितः स्यात् तदा एव, अथवा सौवश्व इत्यत्र औ इति विहितः स्यात् तदा एव तत्र पुंवत्वभावस्य निषेधः प्रवर्तेत। एवं खलु? कुतः तदुच्यते? यतः तत्र ऐच् इति कदा प्रवृत्तः? यदा वृद्धेः निषेधः जातः। वृद्धिः कथं प्राप्ता? वृद्धिः अण इति तद्धितं निमित्तीकृत्य प्राप्ता वर्तते। अतः प्रकृते वृद्धेः संगतिः न, वृद्धेः उपस्थितिः अस्ति एव। वृद्धेः बाधं कृत्वा एव अत्र ऐच् इति प्रवृत्तः। सत्यं, वृद्धेः बाधं कृत्वा अत्र ऐच् इति प्रवृत्तः। अतः तत्र भवता यदुच्यमानं वर्तते, नाम ऐचः प्रकृते
ऐच प्रकृते वृद्धि निषेध कारणात् उत्पन्नः वर्तते। अतः तत्र वृद्धि शब्दस्य उपस्थितिः जायते इति कृत्वा तत्र पुंवत्वस्य तत्र निषेधः वक्तुं शक्यते खलु इति चेत् न, तथा न शक्यते। कुतः? वृद्धिशब्दस्य, वृद्धिवर्णस्य अथवा वृद्धिशब्दस्य तत्र तात्कालिकसाहचर्यं नास्ति, तात्कालिकसाहित्यं नास्ति, तत्र उपधानाभावः वर्तते, नाम साहित्याभावः वर्तते केन? वृद्धिशब्दस्य, वृद्धि इत्यस्य। अतः प्रकृते पुंवत्वनिषेधः न भवति। तदेव अग्रे कथयति किम्? वृद्धेस्तद्धितस्य इत्येतावति उक्ते अपि अग्रे विचारः प्रवर्तते। वृद्धेस्तद्धितस्य क्व तत्र सूत्रे सूत्रं किमुक्तं? वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे, परन्तु तथा न सूत्रितं। कथं सूत्रितं? वृद्धिनिमित्तस्य इति सूत्रितं। तर्हि परन्तु अग्रे कथयति वृद्धेस्तद्धितस्य इत्येतावति उक्ते अपि निमित्तत्वसम्बन्धं वृद्धेः इति षष्ठीमाश्रित्य नाम इत्येतावति उक्ते अपि, नाम एतावदेव यदि उच्यते तथापि निमित्तत्वसम्बन्धं वृद्धेः इति षष्ठीमाश्रित्य वृद्धिनिमित्त तद्धितस्य इत्यर्थलाभे सति, नाम निमित्तार्थलाभः एतावता एव खलु लभ्यते। यदि वृद्धेस्तद्धितस्य इत्येतावदेव यदि सूत्रं क्रियते, एवं खलु? तदेव निमित्तत्वसम्बन्धं वृद्धेः इति षष्ठीम् आश्रित्य यदि एतावदेव सूत्रं क्रियते, कियद् वृद्धेस्तद्धितस्य च तद्धितस्य किं वृद्धेस्तद्धितस्या रक्तविकारे इत्येतावदेव यदि सूत्रं क्रियते, तर्हि तत्र वृद्धेः इति षष्ठीम् आश्रित्य वृद्धिनिमित्ततद्धितस्य इत्यर्थलाभः भवत्येव खलु। अतः इत्यर्थलाभे सति निमित्तग्रहणात्, नाम तत्र निमित्तग्रहणं यद् कृतं तेन निमित्तग्रहणात् ज्ञायते फलोपहितनिमित्तत्वं विवक्षितम् इति विज्ञायते इति भावः। नाम फलोपहितनिमित्तत्वं विवक्षितं वर्तते इति। अग्रे कथयति फलोपहितनिमित्तत्वम् इत्यस्य अर्थः अस्माभिः कृतः एव। नाम तत्र वृद्धिनिमित्तस्य यत् फलं वृद्धिः, तेन उपधानं नाम तात्कालिकसाहित्यं तत्र विवक्षितं वर्तते। तात्कालिकसाहित्यमपि तस्य भवतु, तद् यदि नास्ति, तात्कालिकसाहित्यं यदि वृद्धेः नास्ति, तर्हि तो तत्र पुंवद्भावस्य निषेधः न प्रवर्तते इत्यर्थः। अग्रे कथयति यद्यपि, इदानीं विषयः पूर्णतया स्पष्टः भविष्यति, किं स्वारस्यं पङ्क्तेः। अग्रे कथयति यद्यपि ऐजागमसिद्धवृद्धिं प्रति, नाम ऐजागमः यः कृतः वर्तते सः अपि वृद्धिवर्णः एव वर्तते खलु। ऐजागमसिद्धवृद्धिं प्रति अणप्रत्ययः फलोपहितमेव निमित्तम्, एवं खलु। नाम तत्र ऐजागमः यः कृतः वर्तते, तत्र अण् यः प्रत्ययः वर्तते, सः अण् प्रत्ययः फलोपहितमेव निमित्तं वर्तते। नाम तत्र तस्य कृते सः कारणीभूतः भवति। नाम तस्य तत्र अपेक्षा वर्तते एव, साहित्यं तस्य फलोपहितत्वं तत्र प्रकृते वर्तते एव, फलोपहितमेव निमित्तं। कः? अण् प्रत्ययः। कुतः? यदि अण् प्रत्ययः न स्यात् तर्हि वृद्धेः प्राप्तिः न स्यात्। वृद्धेः प्राप्तिः यदि न स्यात् तर्हि ऐजागमः अपि न स्यात्। यथा ऐजागमः वृद्धेः क्षन्तव्यः, वृद्धेः प्राप्तिः यदि न स्यात् तर्हि वृद्धेः निषेधः एव न स्यात्। वृद्धेः निषेधः एव न स्यात् तर्हि ऐजागमः अपि न स्यात्। ऐजागमः साक्षात् आगत्य न तिष्ठति, तस्य कृते आदौ वृद्धेः निषेधः अपेक्षितः वर्तते। वृद्धेः निषेधात् परमेव तत्र ऐजागमः सिद्ध्यति। अतः उच्यते ऐजागमसिद्धवृद्धिं प्रति, नाम ऐ इति रूपिणी या वृद्धिः वर्तते, औ रूपिणी च या वृद्धिः वर्तते, तां वृद्धिं प्रति अणप्रत्ययः फलोपहितमेव निमित्तम्, नाम सः निमित्तीभूतः प्रकृते भवति इत्यर्थः। तथापि वृद्धिशब्देन विहितां वृद्धिं प्रति
फलोपहितं निमित्तं न भवत्येव इति न दोषः। नाम वृद्धिशब्देन तत्र विहिता वृद्धिः भवेत्। तत्र ऐजागमः यः कृतः तत् सत्यं, सः वृद्धिवर्णः एव अस्ति इति सत्यं, परन्तु सः वृद्धिशब्दमुच्चारे न प्रवृत्तः वर्तते। आम्, तस्य प्रवृत्तौ सति, नाम ऐजागमः भवतु इत्यस्य प्रवृत्तौ सति तत्र अण् इति कारणीरूपः भवति। कुतः? यदा अणं निमित्तीकृत्य वृद्धिः तत्र प्राप्यमाणा वर्तते, तस्याः वृद्धेः निषेधः कृतः सत्यं। ततः परं तत्र ऐजागमः यः विहितः सः तु वृद्धिशब्दमुच्चार्य न विहितः वर्तते। तथापि वृद्धिशब्देन विहितां वृद्धिं प्रति फलोपहितं निमित्तं न भवति इति कुत्र? प्रकृते वैयाकरणः इत्यत्र, अपि च वैयाकरणी इत्यत्र, अपि च सौवश्वी इत्यत्र च फलोपहितं निमित्तत्वं कस्य न भवति? अणः फलोपहितं निमित्तं न भवति। कः? अण् न भवति इत्यर्थः। वृद्धिशब्देन सः अण् इति निमित्तं न भवति इत्यर्थः। अतः तादृशफलोपाधानाभावात् प्रकृते पुंवत्वनिषेधः न भवति, अपि तु पुंवत्वं भवत्येव इत्यर्थः। अग्रे कथयति वृद्धिशब्देन विहिता एव वृद्धि इह गृह्यते इत्यत्रापि इदमेव निमित्तग्रहणं लिङ्गं भवति। तद्व्याख्यानात् इत्युक्तं खलु। नाम वृद्धिशब्देन विहिता एव वृद्धिः यत्र गृहीष्यते तत्र निमित्तग्रहणमेव तत्र लिङ्गं भवति। अतः तत्र निमित्तग्रहणं सूत्रं कृतम्। अन्यथा वृद्धेस्तद्धितस्य आरक्तविकारे इत्येतावत् सूत्रम् उक्त्वापि कार्यं खलु सिद्ध्यति स्म खलु। तथापि निमित्तग्रहणेन एते सिद्धान्ताः तत्र ज्ञाप्यन्ते। अग्रे कथयति अन्यथा ऐजागमात् अत्र फलोपहितनिमित्तत्वस्यापि सत्वात् तन्निमित्तग्रहणं निष्फलं स्यात् इत्यत्र। तदेव ऐजागमात् अत्र फलोपहितनिमित्तत्वस्यापि सत्वात्, नाम फलोपहितनिमित्तत्वं प्रकृते वर्तते एव। कः? सः अण्, यः च वृद्धेः प्रापकः वर्तते। अतः सत्वात् तन्निमित्तग्रहणं निष्फलं स्यात्। अतः तन्निमित्तग्रहणं तत्र निष्फलं स्यात् सूत्रे इत्यर्थः। विस्तरस्तु शब्देन्दुशेखरे द्रष्टव्यः। ततः एव विचारः अत्र कश्चन प्रतिपादितः। अपि च मूलपङ्क्तेः अपि समन्वयनं प्रकृतग्रन्थकारेण कृतं वर्तते। तथापि विस्ताराय इतोपि अधिक चर्चायै तत्र शब्देन्दुशेखरः द्रष्टव्यः इत्यर्थः। एवं तर्हि एते विचाराः प्रकृते कृताः वर्तन्ते। तत्र मूलपङ्क्तेः इतोपि अहं सरलया भाषया, यद्यपि एतावता अवगतम् एव स्यात् भवति, तथापि सरलया भाषया इतोपि यदि वदामि तर्हि तत्र इदमेव वर्तते। नाम प्रकृते ऐच रूपी यः वृद्धिवर्णः वर्तते सः कदाचित् परम्परया, नाम तत्र अन्तःसम्बन्धवशात् तत्र वृद्धिशब्दमुच्चार्य एव तत्र आगतः वर्तते इति किञ्चित् भानं जायते। कुतः? यतः वृद्धेः निषेधं कृत्वा सः प्रवृत्तः वर्तते। वृद्धिः च यः प्राप्यमाणा वर्तते सा वृद्धिः वृद्धिशब्दमुच्चार्य एव प्राप्यमाणा वर्तते। केन? तद्धितेषु च आमादेः इत्यनेन अणन्निमित्तीकृत्य। अतः अण वस्तुतः तत्र यथा वृद्धेः प्राप्त्यर्थं निमित्तं भवति तद्वदेव सः अण वस्तुतः ऐजागमाय अपि निमित्तः भवति इति तत्र सः अण यथा वृद्ध्यर्थं निमित्तं भवति तद्वत् ऐजागमाय अपि निमित्तं भवति इति कृत्वा निषेधः क्रियते। कस्याः? वृद्धेः क्रियते। अतः वृद्धेः निषेधं कृत्वा एव प्रकृते ऐच् इति प्रवर्तते इति कृत्वा तत्र अन्तःसम्बन्धवशात् तत्र इत्थं भाति यत् प्रकृते पुंवद्भावनिषेधः स्यात् इति। परन्तु तथा न। यतोहि भवतु नाम अण् इति तत्र ऐजागमाय निमित्तं
यतः अण यद्यपि साक्षात् निमित्तं नास्ति परन्तु परम्परया निमित्तम् अस्ति। कुतः? यथा अण यदि न स्यात् तर्हि वृद्धेः प्राप्तिः न स्यात्, वृद्धेः प्राप्तिः यदि न स्यात् तर्हि वृद्धेः निषेधः न स्यात्, वृद्धेः निषेधः न स्यात् तर्हि वृद्धेः निषेधात् परं तत्र ऐजागमोऽपि न स्यात् इति। बहुतु नाम तत्र वृद्धिशब्दस्य परम्परया अण इति प्रत्ययं निमित्तीकृत्य कश्चन सम्बन्धः, परन्तु तत्र ऐच इति आगमः यः उक्तः वर्तते, येन च उक्तः वर्तते, न यवाभ्यां पदान्ताभ्यां पूर्वं तु ताभ्याम् ऐच इत्यनेन सूत्रेण यः ऐजागमः उक्तः वर्तते, सः ऐजागमः तत्र वृद्धिशब्दम् उच्चार्य नोक्तः वर्तते। अतः एव प्रकृते तत्र वैयाकरणी इत्यस्य पुंवद्भावः न भवति इति, पुंवद्भाव निषेधः न भवति, अर्थात् पुंवद्भावस्तु भवत्येव, सौवश्वभार्य इत्यत्रापि भवत्येव। अतः एव तत्र उक्तवान् वृद्धिशब्देन वृद्धिं प्रति फलोपधानाभावात् इह पुंवत्, नाम पुंवत्वं भवत्येव इत्यर्थः। अतः प्रकृते एवं रीत्या सिद्धान्तं पुरस्कृत्य तत्र वैयाकरणभार्यः अपि च सौवश्वभार्यः इत्यादिषु प्रयोगेषु पुंवद्भावव्यवस्था ज्ञातव्या। एतं विचारं पश्यन्तु, चिन्तयन्तु, नावगम्यत् चेत् वारं वारं पठन्तु, निश्चयेन अवगमनं भवति। अतः अद्य एतावत्पर्यन्तमेव वयं पठिष्यामः। अग्रे पुनरपि अग्रिमं पुंवद्भावनिषेधम् आदाय अग्रिमपाठे उपस्थिताः भवामः। अत्रैव मङ्गलम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।